अविश्रान्तं तिष्ठन्न कृतकवचः कन्दरपुटी अविश्रान्तं तिष्ठन्न कृतकवचः कन्दरपुटी कुटीरान्तः प्रौढं नखरुचिपटाळीं प्रकटयन् कुटीरान्तः प्रौढं नखरुचिपटाळीं प्रकटयन् प्रचण्डं खण्डत्वं नयतु मम कामाक्षि तरसा प्रचण्डं खण्डत्वं नयतु मम कामाक्षि तरसा तमो वेतण्डेन्द्रं तव चरणकण्ठीरवपतिः तमो वेतण्डेन्द्रं तव चरणकण्ठीरवपतिः पुरस्तात् कामाक्षि प्रचुररसमाखण्डलपुरी पुरस्तात् कामाक्षि प्रचुररसमाखण्डलपुरी पुरन्ध्रीणां लास्यं तव ललितमालोक्य सेनकैः पुरन्ध्रीणां लास्यं तव ललितमालोक्य सेनकैः नखश्रीभिः स्मेरा बहुवितनुते नूपुररवैः नखश्रीभिः स्मेरा बहुवितनुते नूपुररवैः चमत्कृत्या शङ्के चरणयुगली चारुरचनाः चमत्कृत्या शङ्के चरणयुगली चारुरचनाः सरोजं निन्दन्ति नखकिरणकर्पूरशिशिरा सरोजं निन्दन्ति नखकिरणकर्पूरशिशिरा निषिक्ता मारारेर्मुकुटशिशिरेखा हिमजलैः निषिक्ता मारारेर्मुकुटशिशिरेखा हिमजलैः स्फुरन्ति कामाक्षि स्फुटरुचिमये पल्लवचये स्फुरन्ति कामाक्षि स्फुटरुचिमये पल्लवचये तवाधत्ते मैत्रीं पथिकसुदृशा पादयुगली तवाधत्ते मैत्रीं पथिकसुदृशा पादयुगली नतानां सम्पत्तेरनवरतमाकर्षणजपः नतानां सम्पत्तेरनवरतमाकर्षणजपः प्ररोहत् संसार प्रसरगरिमस्तम्भनजपः प्ररोहत् संसार प्रसरगरिमस्तम्भनजपः त्वदीयः कामाक्षि स्मरहरमनोमोहनजपः त्वदीयः कामाक्षि स्मरहरमनोमोहनजपः पटीयान्नः पायात् पदनलिनमञ्जीरनिनदः पटीयान्नः पायात् पदनलिनमञ्जीरनिनदः वितन्विधानाथे मम शिरसि कामाक्षि कृपया वितन्विधानाथे मम शिरसि कामाक्षि कृपया पदाम्भोजन्यासं पशुपरिवृढप्राणदयिते पदाम्भोजन्यासं पशुपरिवृढप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पा परिसरं पिबन्तो यन्मुद्रां प्रकटमुपकम्पा परिसरं दृशानानद्यन्ते नलिनभवनारायणमुखः दृशानानद्यन्ते नलिनभवनारायणमुखः प्रणामोद्यद्बृन्दारक मुकुटमन्दारकलिका प्रणामोद्यद्बृन्दारक मुकुटमन्दारकलिका विलोलल्लोलम्ब प्रकरमय धूमप्रचुरिमा विलोलल्लोलम्ब प्रकरमय धूमप्रचुरिमा प्रदीप्तः पादाब्ज द्युतिवितति पाटल्यलहरी प्रदीप्तः पादाब्ज द्युतिवितति पाटल्यलहरी कृशानोः
कामाक्ष्या मम दहतु संसारविपिनं कृशानुः कामाक्ष्या मम दहतु संसारविपिनं वलक्षश्रीरुक्षाधिप शिशुसदृक्षा तव नखैः वलक्षश्रीरुक्षाधिप शिशुसदृक्षा तव नखैः जिघृक्षुर्दक्षत्वं सरसिरुहभिक्षुत्वकरणे जिघृक्षुर्दक्षत्वं सरसिरुहभिक्षुत्वकरणे क्षणान्मे कामाक्षि क्षुपितभवसंक्षोभगरिमा क्षणान्मे कामाक्षि क्षुपितभवसंक्षोभगरिमा वचो वैचक्षण्यं चरणयुगली पक्ष्मलयतात् वचो वैचक्षण्यं चरणयुगली पक्ष्मलयतात् समन्तात् कामाक्षि क्षततिमिरसंतानसुभगान् समन्तात् कामाक्षि क्षततिमिरसंतानसुभगान् अनन्ताभिर्भाभिर्दिनमनुदिगन्तान् विरचयन् अनन्ताभिर्भाभिर्दिनमनुदिगन्तान् विरचयन् अहन्ताया हन्ता मम जडिमदन्तावलरिपुः अहन्ताया हन्ता मम जडिमदन्तावलरिपुः बिभिन्तां सन्तापं तव चरणचिन्तामणिरसौ बिभिन्तां सन्तापं तव चरणचिन्तामणिरसौ दधानो भास्वत्ताममृतनिलयो లోహితవపుః। ఈ శ్లోకంలో నవగ్రహాలన్నీ కూడా చెప్పబడినాయి కాబట్టి నవగ్రహ స్తుతిగా కూడా ఈ శ్లోకం చక్కగా ఉపకరిస్తుంది కాబట్టి ఈ శ్లోకం చాలా ఇంపార్టెంట్। ఈ శ్లోకాన్ని చదువుకున్నప్పుడు మనకి అన్ని విధాలుగా గ్రహశాంతి జరుగుతుంది కాబట్టి ఈ శ్లోకము ఎక్కువగా స్మరించుకోదగినది। దధానో భాస్వత్తామమృతనిలయో లోహితవపుః దధానో భాస్వత్తామమృతనిలయో లోహితవపుః వినమ్రాణాం సౌమ్యో గురురపి కవిత్వం చ కలయన్ వినమ్రాణాం సౌమ్యో గురురపి కవిత్వం చ కలయన్ గతౌ మందో గంగాధర महिषि कामाक्षि भजतां गतौ मंदो गंगाधर महिषि कामाक्षि भजतां तमः केतुर्मातः तव चरणपद्मो विजयते तमः केतुर्मातः तव चरणपद्मो विजयते नयन्तीं दासत्वं नलिनभवमुख्यान सुलभा नयन्तीं दासत्वं नलिनभवमुख्यान सुलभा प्रदानाद्दीनानाममरतरु दौर्भाग्यजननीं प्रदानाद्दीनानाममरतरु दौर्भाग्यजननीं जगज्जन्मक्षेमा क्षयविधिषु कामाक्षि पदयोः जगज्जन्मक्षेमा क्षयविधिषु कामाक्षि पदयोः धुरीणामीष्टेक स्तव भणितुमाहो पुरुषिकां धुरीणामीष्टेक स्तव भणितुमाहो पुरुषिकां जनोऽयं सन्तप्तो जननि भवचण्डांशुकिरणैः जनोऽयं सन्तप्तो जननि भवचण्डांशुकिरणैः अलब्ध्वैकं सीतं कणमपि परज्ञानपयसः अलब्ध्वैकं सीतं कणमपि परज्ञानपयसः तमो मार्गे पान्थ स्तव झटिति कामाक्षि शिशिरां तमो मार्गे पान्थ स्तव झटिति कामाक्षि शिशिरां
पदाम्भोजच्छायां परमशिवजाये मृगयते पदाम्भोजच्छायां परमशिवजाये मृगयते जयत्यम्ब श्रीमन्नखकिरणचीनां शुकमयं जयत्यम्ब श्रीमन्नखकिरणचीनां शुकमयं वितानं बिभ्राणे सुरमकुटसङ्घट्टमसृणे वितानं बिभ्राणे सुरमकुटसङ्घट्टमसृणे निजारुण्यक्षौमास्तरणवति कामाक्षि सुलभा निजारुण्यक्षौमास्तरणवति कामाक्षि सुलभा बुधैः संविन्नारी तव चरणमाणिक्यभवने बुधैः संविन्नारी तव चरणमाणिक्यभवने प्रतीमः कामाक्षि स्फुरिततरुणादित्यकिरणा प्रतीमः कामाक्षि स्फुरिततरुणादित्यकिरणा श्रियो मूलद्रव्यं तव चरणमद्रीन्द्रतनये श्रियो मूलद्रव्यं तव चरणमद्रीन्द्रतनये सुरेन्द्रासामा पूरयति यदसौध्वान्तमखिलं सुरेन्द्रासामा पूरयति यदसौध्वान्तमखिलं धुनीते दिग्भागानपि च महसा पाटलयते धुनीते दिग्भागानपि च महसा पाटलयते महाभाष्यव्याख्या पटुशयनमारोपयति वा महाभाष्यव्याख्या पटुशयनमारोपयति वा स्मरव्यापारेर्ष्यापि सुना निटलङ्कारयति वा स्मरव्यापारेर्ष्यापि सुना निटलङ्कारयति वा द्विरेफाणामध्या सयति सततं वाधिवसतिं द्विरेफाणामध्या सयति सततं वाधिवसतिं प्रणम्रान् कामाक्ष्याः पदनलिनमाहात्म्यगरिमा प्रणम्रान् कामाक्ष्याः पदनलिनमाहात्म्यगरिमा विवेकाम्भस्रोतस्नपनपरिपाटी शिशिरिते विवेकाम्भस्रोतस्नपनपरिपाटी शिशिरिते समीभूते शास्त्र स्मरणहल संकर्षणवसात् समीभूते शास्त्र स्मरणहल संकर्षणवसात् सतां चेतः क्षेत्रे वपति तव कामाक्षि चरणो सतां चेतः क्षेत्रे वपति तव कामाक्षि चरणो महासंवित्सस्य प्रकरपरबीजं गिरिसुते महासंवित्सस्य प्रकरपरबीजं गिरिसुते दधानो मन्दार स्तबकपरिपाटीं नखरुचा दधानो मन्दार स्तबकपरिपाटीं नखरुचा वहन् दीप्ताशोणाङ्गुळि पटलचाम्पेयकलिकाः वहन् दीप्ताशोणाङ्गुळि पटलचाम्पेयकलिकाः अशोकोल्लासं नः प्रचुरयतु कामाक्षि चरणो अशोकोल्लासं नः प्रचुरयतु कामाक्षि चरणो विकासी वासन्तः समय इव ते सर्वदयिते विकासी वासन्तः समय इव ते सर्वदयिते नखां सुप्राचुर्य प्रसृमरमराळाभिधवलः नखां सुप्राचुर्य प्रसृमरमराळाभिधवलः स्फुरन्मञ्जीरोद्यन्मरकत महशैवलयुतः
स्फुरन्मञ्जीरोद्यन्मरकत महशैवलयुतः भवत्याः कामाक्षि स्फुटचरणपाटल्यकपटो भवत्याः कामाक्षि स्फुटचरणपाटल्यकपटो नदस्यो नाभिख्यो नगपतितनूजे विजयते नदस्यो नाभिख्यो नगपतितनूजे विजयते धुनानं पङ्कौघं परमसुलभं कण्टककुलैः धुनानं पङ्कौघं परमसुलभं कण्टककुलैः विकासव्यासङ्गं विदधदपराधीनमनिशं विकासव्यासङ्गं विदधदपराधीनमनिशं नखेन्दुज्योत्स्नाभिर्विशदरुचिकामाक्षि नितरां नखेन्दुज्योत्स्नाभिर्विशदरुचिकामाक्षि नितराम् असामान्यं मन्ये सरसिजमिदं ते पदयुगम् असामान्यं मन्ये सरसिजमिदं ते पदयुगम् करीन्द्राय द्रुह्यत्यलसगतिलीलासु विमलैः करीन्द्राय द्रुह्यत्यलसगतिलीलासु विमलैः पयोजैर्मात्सर्यं प्रकटयति कामं कलयते पयोजैर्मात्सर्यं प्रकटयति कामं कलयते पदाम्भोजद्वन्द्वं तव तदपि कामाक्षि हृदयं पदाम्भोजद्वन्द्वं तव तदपि कामाक्षि हृदयं मुनीनां शान्तानां कथमनिशमस्मै स्पृहदयते मुनीनां शान्तानां कथमनिशमस्मै स्पृहदयते निरस्ताशोणिम्ना चरणकिरणानां तव शिवे निरस्ताशोणिम्ना चरणकिरणानां तव शिवे समिन्धाना सन्ध्या रुचिरचलराजन्यतनये समिन्धाना सन्ध्या रुचिरचलराजन्यतनये असामर्थ्यादेवं परिभवितुमेतत्समरुचाम् असामर्थ्यादेवं परिभवितुमेतत्समरुचां सरोजानां जाने मुकुलयति शोभां प्रतिदिनं सरोजानां जाने मुकुलयति शोभां प्रतिदिनम् उपादिक्षद्दाक्ष्यं तव चरणनामा गुरुरसौ उपादिक्षद्दाक्ष्यं तव चरणनामा गुरुरसौ मराळानां शङ्के मसृणगतिलालित्य शरणौ मराळानां शङ्के मसृणगति लालित्य शरणौ अतस्ते तनिस्तन्द्रं नियतममुना सख्यपदवीम् अतस्ते तनिस्तन्द्रं नियतममुना सख्यपदवीं प्रपन्नं पाथोजं प्रतिदधति कामाक्षि कुतुकं प्रपन्नं पाथोजं प्रतिदधति कामाक्षि कुतुकं दधानैः संसर्गं प्रकृतिमलिनैः षट्पदकुलैः दधानैः संसर्गं प्रकृतिमलिनैः षट्पदकुलैः द्विजाधीशश्लेघा विधिषु विदधद्भिर्मुकुलतां द्विजाधीशश्लेघा विधिषु विदधद्भिर्मुकुलतां रजो मिश्रैः पदैर्नियतमपि कामाक्षि पदयोः रजो मिश्रैः पदैर्नियतमपि कामाक्षि पदयोः विरोधस्ते युक्तो विषमशरवैरिप्रियतमे विरोधस्ते युक्तो विषमशरवैरिप्रियतमे कवित्वश्रीमिश्रीकरण निपुणौ रक्षणचणौ
कवित्वश्रीमिश्रीकरणनिपुणौ रक्षणचणौ विपन्नानां श्रीमन्नलिनमसृणौ शोणकिरणौ विपन्नानां श्रीमन्नलिनमसृणौ शोणकिरणौ मुनीन्द्राणामन्तःकरणसरणौ मन्दशरणौ मुनीन्द्राणामन्तःकरणसरणौ मन्दशरणौ मनोज्ञौ कामाक्ष्या दुरितहरणौ नौमि चरणौ मनोज्ञौ कामाक्ष्या दुरितहरणौ नौमि चरणौ परस्मात् सर्वस्मादपि च परयोर्मुक्तिकरयोः परस्मात् सर्वस्मादपि च परयोर्मुक्तिकरयोः नखश्रीभिर्ज्योत्स्ना कलिततुलयोस्ताम्रतलयोः नखश्रीभिर्ज्योत्स्ना कलिततुलयोस्ताम्रतलयोः निलीये कामाक्ष्या निगमनुयोर्नाकिनतयोः निलीये कामाक्ष्या निगमनुयोर्नाकिनतयोः निरस्तप्रोन्मीलन् नलिनमदयोरेव पदयोः निरस्तप्रोन्मीलन् नलिनमदयोरेव पदयोः स्वभावादन्योन्यं किसलयमपीदं तव पदं स्वभावादन्योन्यं किसलयमपीदं तव पदं मृदिम्ना शोणिम्ना भगवति दधाते सदृशतां मृदिम्ना शोणिम्ना भगवति दधाते सदृशतां वने पूर्वस्वेच्छा सततमवने किं तु जगतां वने पूर्वस्वेच्छा सततमवने किं तु जगतां परस्येत्थं भेदः स्फुरति हृदि कामाक्षि सुधियां परस्येत्थं भेदः स्फुरति हृदि कामाक्षि सुधियाम्।